योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे शुक्लपक्षे पञ्चम्यां बुधवासरे एतदनुसारम् एप्रिल् मासस्य द्वितीयदिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं स्वजीवनं मङ्गलं कर्तुं मङ्गलाचरणपूर्वकमेतस्य सद्ग्रन्थस्य वयं मिलित्वा उपासनां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। पुनरेकवारं विभोः मङ्गलं कामयन् भगवत्पादाः ब्रह्मतत्त्वमसि भावयात्मनि इति ध्रुवपङ्क्त्या आत्मतत्त्वस्य ब्रह्मतत्त्वस्य यदुपदेशं ददति तत्र किं रहस्यं किं तात्पर्यं तत् पुनरेकवारं वयं विशेषतः शृणुमः। तर्हि एकमेव सदनेककारणं कारणान्तरनिरासकारणं कार्यकारणविलक्षणं स्वयं ब्रह्मतत्त्वमसि भावयात्मनि। एतस्य श्लोकस्य किं तात्पर्यं किं च रहस्यं तत् पुनरेकवारम् अस्माभिः चर्च्यते। तर्हि इदं चैतन्यम् एकरसमस्ति। चैतन्यम् एकरसं किन्तु इदं चैतन्यं तत्र शरीरं भिन्नं मनः भिन्नं बुद्धिः भिन्ना द्रष्टारूपेण साक्षिरूपेण भावकरूपेण विचारकरूपेण एतस्य द्वैतप्रपञ्चस्य कारणं वर्तते। इदं चैतन्यं द्वैतप्रपञ्चस्य कारणमस्ति।
इति अत्र उक्तम्। एवं च इदं चैतन्यम्, इदं ब्रह्म, इदम् आत्मतत्त्वम् एतस्य सम्पूर्णस्य विश्वस्य उपादानकारणं निमित्तकारणं च वर्तते। अत एव अस्माभिः उच्यते यद् अभिन्ननिमित्तोपादानकारणरूपेण इदं चैतन्यम्, इदं ब्रह्म सदा सर्वदा विराजते। तर्हि कदाचित् प्रश्नः भवति, यदस्माकं मनसि यः भ्रमः भवति, या भ्रान्तिः भवति, तस्य भ्रमस्य तस्याः भ्रान्तेः अपि कारणं किम्? इदं चैतन्यमेव वर्तते। तर्हि अस्माभिरेव विचारः कर्तव्यः। यदा ब्रह्मतत्त्वस्य चिन्तनं क्रियते तदानीं तु प्रायः ज्ञानं भवति, किन्तु ब्रह्मतत्त्वस्य आधिपत्यं न स्वीक्रियते, शरीरस्य आधिपत्यं स्वीक्रियते चेत् देहाध्यासः भवति, मनसः आधिपत्यं स्वीक्रियते चेत् अन्तःकरणाध्यासः भवति, इन्द्रियाणाम् आधिपत्यं स्वीक्रियते चेत् इन्द्रियाध्यासः भवति। तेन कारणेन स्वरूपविस्मृतिः भवति। सर्वम् अस्माकं नेत्रयोः पुरस्तादेव वर्तते, किन्तु कस्य सत्ता अस्माभिः स्वीक्रियते, कस्य आधिपत्यं स्वीक्रियते, तेनाधारेण निर्णयः भवति। तर्हि अत्र माहात्म्यं वर्तते दृष्टिकोणस्य। परमात्मना ब्रह्मणा एतत् सर्वं प्रदत्तं, किन्तु अस्माकं दृष्टिः कुत्र अस्ति, तेनाधारेण अग्रिमा यात्रा भवति। अत एव भगवत्पादाः कथयन्ति ब्रह्मतत्त्वमसि भावयात्मनि, अर्थात् एतस्यैव वाक्यस्य मुहुर्मुहुर्विचारः क्रियते चेदेव चैतन्यस्य सत्ता भविष्यति, एवं च मिथ्याज्ञानात् अस्माकं निवृत्तिः भविष्यति। पुनः पुनः एतस्य चिन्तनं परमावश्यकं। नान्यथा ब्रह्मतत्त्वस्य चिन्तनं विना सर्वत्र भ्रमः अस्ति, सर्वत्र भ्रान्तिः अस्ति। सर्वेपि जनाः जीवन्ति, किन्तु कस्य जीवनस्य लक्ष्यं किं, ध्येयं किं, कार्यं किं, प्रयोजनं किं, कारणं किं, दृष्टिः कुत्र, स्वजीवने प्राधान्यं कस्य, एतत् सर्वं महत्त्वपूर्णं वर्तते। कारणं परमात्मना विवेकबुद्धिस्तु सर्वेभ्यः प्रदत्ता वर्तते, किन्तु कः विवेकबुद्ध्याः प्रयोगं करोति तेनाधारेण निर्णयः भवति। तर्हि अत्र विवेकबुद्धिः इत्यस्य इदमेव तात्पर्यं वर्तते यत् सदसत् वस्तुनः विवेकः इति विवेकबुद्धिः। किं नाशवन्तं किं शाश्वतम् एतस्यापि विचारः यस्यां बुद्ध्यां भवति सा विवेकपूर्णा बुद्धिः। कुत्र मम आत्मकल्याणं, कुत्र मम अहितम्, एतत् सर्वमपि प्रतिक्षणं या विचारयति सा विवेकबुद्धिः। तर्हि अत्र भगवत्पादाः कथयन्ति यत् चैतन्येन एव इदं जगत् सृष्टम्। अतः समग्रस्य विश्वस्य मूलं कारणम् इदं चैतन्यम्, इदं ब्रह्म, इदम् आत्मतत्त्वं वर्तते। एवं च इदं चैतन्यम् एव स्वस्य अधिष्ठानमस्ति। अत्र उक्तं वर्तते स्वस्य अधिष्ठानमस्ति। इदमेव चैतन्यं स्वस्यैव कारणं वर्तते। तस्य चैतन्यस्य कारणम् अन्यत् किमपि नास्ति, स्वयमेव कारणम्।
तद्वत् उद्घाटितलोचनाभ्यां नेत्राभ्याम् अस्माभिः यत् जगत् दृश्यते तस्य कारणमपि इदं चैतन्यं वर्तते। निमीलितलोचनाभ्यां या अनुभूति क्रियते तस्यापि कारणम् इदं चैतन्यमेवास्ति, इदं ब्रह्म एव वर्तते। तर्हि जगतः सन्दर्भे, चेतनायाः सन्दर्भे यदि मूलकारणरूपेण किमपि अवगम्यते चेत् इदं चैतन्यम्। अतः कार्यकारणाभ्यां भिन्नम् इदं चैतन्यं नास्ति। यदि कार्यं भवति चेत् तस्य कार्यस्य कारणमपि ब्रह्मतत्त्वम्। यदि कारणं भवति, कारणाधारेण कार्यं भवति चेत् तस्यापि कारणम् इदं चैतन्यम्। कार्यकारणयोः नित्यसम्बन्धः वर्तते। नित्यसम्बन्धः नाम यदि किमपि कार्यमस्ति चेत् तस्य किमपि कारणं भवति, एवं च कारणं विना कार्यं न भवति। उभयोः सङ्गतिः कृता वर्तते। नित्यनैरन्तर्येण इयं यात्रा चलति। कार्यकारणयोः नित्यसम्बन्धः, एतद् वाक्यं न विस्मर्तव्यं। किन्तु अत्र भगवत्पादाः निरूपयन्ति यत् कार्यकारणाभ्यां विलक्षणम् इदं चैतन्यम्। अर्थात् कार्यमपि ततः एव समुद्भूतं भवति, कारणमपि तत्रैव समुद्भूतं भवति। अतः इदं चैतन्यम्, इदं ब्रह्म कार्यकारणाभ्यामपि भिन्नम्। कारणं किं? तर्हि कार्यस्य कारणस्य प्रत्ययः बुद्धिः वर्तते। बुद्धिः कार्यानुसारिणी। एकं लक्षणं प्रदत्तं वर्तते बुद्ध्याः। किं लक्षणं? तर्हि बुद्धिः कार्यानुसारिणी। कार्यं कर्तुं प्रेरयति सा बुद्धिः। एवं च कार्यं तदानीमेव आपतति यदा तस्य कार्यस्य किमपि कारणं भवति। तर्हि अयमात्मा बुद्ध्याः भिन्नः वर्तते। अत्र बुद्ध्याः इति पंचमी एकवचनम्। अयमात्मा बुद्धेः भिन्नः अस्ति। अत्र बुद्धेः अपि पंचमी एकवचनं। रूपद्वयं भवति। यथा रुच्याः रुचेः इति रूपद्वयं भवति, तद्वत् बुद्धिशब्दस्यापि रूपाणि, तत्रापि पंचमी एकवचनं। तर्हि अयमात्मा भिन्नः। कस्याः भिन्नः? तर्हि बुद्ध्याः भिन्नः, बुद्धेः भिन्नः। तर्हि कार्यस्य कारणस्य जन्म यस्मात् भवति तच्चैतन्यं तद् ब्रह्म। ब्रह्मणः किमपि कार्यमपि नास्ति। कार्यं नास्ति चेत् कारणमपि नास्ति। तथापि परमसत्यस्य अज्ञानमस्ति इति एकम् आवरणं ज्ञानस्य। यदि कश्चित् पृच्छति अज्ञानं नाम किम्, सावधानेन श्रोतव्यम्। महत्वपूर्णः अयम् एकः विषयः। अज्ञानम् अर्थात् किम्? कश्चित् पृच्छति तर्हि एकम् उत्तरं भवति, ज्ञानस्य अभावः इति अज्ञानम्। सत्यं, सरलतया ज्ञातुं शक्यते। किन्तु अत्र महत्वपूर्णम् उत्तरम् इदमस्ति, ज्ञानस्य उपरि आवरणम् इति अज्ञानम्। अज्ञानस्य एव अपरं नाम माया। तर्हि माया नाम ज्ञाने यदागतम् आवरणं तद् अज्ञानं, सा माया।
ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः इति चतुश्लोकी भागवते द्वितीयः अयं श्लोकः। तर्हि ज्ञाने आगतम् आवरणम् अर्थात् माया तया कारणेन वा तस्याः कारणेन मायायाः कारणेन ज्ञानम् आवृतं भवति, आच्छादितं भवति। तेनेव कारणेन चैतन्यस्य सत्तायां वा अत्र यत् चैतन्यतत्त्वं सत्यम् अस्ति, यस्य चैतन्यस्य सत्ता अस्ति, यस्य चैतन्यस्य अस्तित्वम् अस्ति इति अस्माभिः विस्मर्यते। तस्य आधिपत्यं न भवति, तस्य चिरन्तना स्मृतिः न भवति इति कृत्वा मायायाः आवरणमागच्छति, बुद्धिः कार्यान्विता भवति, मनः कार्यान्वितं भवति, एवं च आत्मा एव सर्वे सर्वा अस्ति इति अस्माभिः विस्मर्यते। एतद् विस्मरणम् अर्थात् अज्ञानम्, एतद् विस्मरणं नाम भ्रमः, एतद् विस्मरणं नाम भ्रान्तिः, एतद् विस्मरणं नाम माया। माया इदमेव करोति, मायायाः इदमेव कार्यं। स्वस्वरूपं यदा विस्मर्यते तस्य अर्थः भवति माया इदानीं कार्यान्विता अस्ति इति कृत्वा एव अहं स्वस्वरूपानुसन्धानं कर्तुं न शक्नोमि। नान्यथा प्रतिक्षणम् इदं ज्ञानं यदि जागृतं भवति, ब्रह्मतत्त्वमसि भावयात्मनि, इदं ज्ञानं प्रतिक्षणं जागृतं भवति चेत् माया तत्र किमपि कार्यं कर्तुं न शक्नोति, तत्र मायायाः प्रभावः न भवति। अत एव अस्माकं परम्परायां मन्त्रजपः बहु महत्त्वपूर्णः। तत्रापि अजपाजप अवस्था बहु महत्त्वपूर्णा अस्ति। तेन मनुष्यः आभ्यन्तरजगतः जागृतः भवति। अत्र आभ्यन्तरजगतः इति पञ्चमी एकवचनं। तस्मात् सः जागृतः भवति इति अत्र कथनस्य तात्पर्यं वर्तते। तर्हि इदं चैतन्यम् अपि मायया भिन्नं वा मायायाः भिन्नं वर्तते, कार्यकारणाभ्यां भिन्नं वर्तते। इदमेव चैतन्यतत्त्वम् अहम् अस्मि एतादृशः भावः, अर्थात् मायायाः अपि भिन्नं यद् चैतन्यं तदेव चैतन्यम् अहम्, एतादृशः विचारः नैरन्तर्येण कर्तव्यः। अहर्निशं सेवामहे इति भावनया कर्तव्यः। इदमेव तात्पर्यं वर्तते एतस्य ध्यानसाधना प्रकरणस्य। प्रबुद्धपुरुषाः यदा सुप्ताः भवन्ति तस्मिन् समयेपि ते जागृताः भवन्ति। अस्माकं स्थितिस्तु जाग्रतावस्थायामपि सुषुप्तावस्थावत् भवति। भ्रमः भवति इति कृत्वा वयं वदामः यदिदानीम् अस्माकं जागरणं वर्तते, किन्तु अत्र शास्त्रेषु उक्तं वर्तते जागरणं नाम न केवलं दिवसे सूर्योदयः सञ्जातः, निद्रा त्यक्ता, शय्या त्यक्ता, एवं च अस्माकं जागरणं जातम् इति जागरणं न, अपितु ब्रह्मतत्त्वमसि भावयात्मनि इत्यस्य नित्यसंस्मरणं, प्रतिक्षणम् एतस्य वाक्यस्य बोधः चेद् मनुष्यः आभ्यन्तरजगतः जागृतः अस्ति इति प्रमाणम्। या निशा सर्वभूतानां तद्वत् यदा कदापि ते जागृताः भवन्ति। अग्रे पुनः भगवत्पादाः कथयन्ति निर्विकल्पकमनल्पमक्षरं यत्क्षराक्षरविलक्षणं परं नित्यमव्ययसुखं निरञ्जनं ब्रह्मतत्त्वमसि भावयात्मनि। पुनः रथोद्धता, पुनश्च अत्र पदच्छेदः। निर्विकल्पकं
अनल्पम अक्षरम यत् क्षराक्षर विलक्षणम परम नित्यम अव्यय सुखम निरंजनम ब्रह्म तत् त्वम असि भावय आत्मनि। अत्र भावय इति क्रियापदं वर्तते, तद् न विस्मर्तव्यं। त्वम आत्मनि भावय, एतस्यैव विचारं कुरु। अत्रैव भावना कर्तव्या, संवेदनया अत्रैव जीवनं यापनीयम्, अत्रैव विचाराः कर्तव्याः। अत्र विचाराः कर्तव्या इति न, अपितु अत्र एकस्यैव विषयस्य विचारः कर्तव्यः। सः विचारः कः? तत्त्वमसि वा अहं ब्रह्मास्मि। अहं ब्रह्मास्मि इत्यत्रापि यदा पदच्छेदः कर्तव्यः भवति चेत् केचन जनाः पदच्छेदं कुर्वन्ति, अहं ब्रह्मा अस्मि, अहं ब्रह्मा अस्मि इति पदच्छेदः भवति, किन्तु अत्र तादृशः पदच्छेदः नास्ति। अहं ब्रह्म अस्मि। किं कथयति अयं श्लोकः? तर्हि अत्र पुनः उक्तं यद् ब्रह्मतत्त्वं मायायाः भिन्नं वर्तते, मुक्तमस्ति, भूमा अर्थात् अनल्पमस्ति। चैतन्यतत्त्वं कीदृशमस्ति? अनल्पमस्ति। तावान् तस्य विस्तारः वर्तते। इदं चैतन्यम् अविनाशी अस्ति, क्षराक्षराभ्यां भिन्नमस्ति। क्षरमर्थात् किम्, अक्षरमर्थात् किम्, अग्रे वयं विस्तृततया पश्यामः। इदं चैतन्यं परम् अस्ति, इदं चैतन्यं नित्यम् अस्ति, इदं चैतन्यम् अखण्डम् अस्ति, इदं चैतन्यम् आनन्दस्वरूपम् अस्ति, इदं चैतन्यं निष्कलङ्कम् अस्ति, तदेव चैतन्यं त्वम् असि। चैतन्यस्य यानि विशेषणानि, चैतन्यस्य ये गुणाः, चैतन्यस्य यद् वैलक्षण्यं, तत्सर्वं तवाप्यस्ति, ममाप्यस्ति, अस्माकं सर्वेषाम् अस्ति। किन्तु ज्ञाने मायायाः आवरणम् आगच्छति इति कृत्वा वयम् एतत् सर्वमपि विस्मरामः, सर्वमपि विस्मरामः। अतः प्रातः एतस्मिन् विषयेपि अस्माकं जागरणं भवेत्, न केवलम् उत्थानं भवेत्। यथा कठोपनिषदि उक्तम्, उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत, क्षुरस्य धारा निशिता दुरत्यया दुर्गम पथस्तत् कवयो वदन्ति। तर्हि अत्रापि तत् पुनः उक्तम्, उत्तिष्ठत। तर्हि उत्थानं तु जातं, किन्तु उत्थानानन्तरं जाग्रत, जागरणं जातं वा न, अत्र तत् प्रोक्तं वर्तते। तर्हि इदं चैतन्यं मायया निर्मितं नास्ति। मायायाः निर्माणं चैतन्यं करोति, चैतन्यस्य निर्माणं माया न करोति। अर्थात् अत्र माया कारणरूपा नास्ति चैतन्यस्य। चैतन्यं माया न सृजति, माया चैतन्यं न सृजति, अपितु मायां सृजति चैतन्यम्। अतः एतद् मायया निर्मितं नास्ति। अतः किमुक्तं? निर्विकल्पकम्। अत्र निर्विकल्पकम् अर्थात् विकल्परहितम्, अर्थात् द्वैतरहितम् इति निर्विकल्पकम्। एकं विशेषणं पुनः एतेषु पुनरेकवारं कथयामि, एतेषु सर्वेषु श्लोकेषु चैतन्यस्य ब्रह्मणः आत्मनः विशेषणानि प्रदत्तानि सन्ति। सर्वाण्यपि विशेषणानि चैतन्यस्यैव वर्तन्ते। तानि विशेषणानि अस्माभिः दृढतया स्मर्तव्यानि सन्ति इति कृत्वा तस्य वैलक्षण्यं प्रतिपादयन्ति भगवत्पादाः। एतस्य चैतन्यस्य, एतस्य ब्रह्मणः किं वैलक्षण्यं, का विशिष्टता? तर्हि मायया निर्मितम् इदं चैतन्यं नास्ति। इदमपि वैशिष्ट्यम्, इदमपि वैलक्षण्यं,
पश्चात् पुनः कथयति इदं चैतन्यं भिन्नं वर्तते कस्मात् तर्हि क्षराक्षराभ्यां नाम तर्हि क्षर नाम यस्य नाशः निश्चितः वर्तते तस्मादपि भिन्नम् अर्थात् एतस्य ब्रह्मतत्त्वस्य नाशः नास्ति। यथा श्रीमद्भगवद्गीतायां पञ्चदशोऽध्यायः तत्र आगच्छति क्षराक्षर, यथा त्रयोदशेऽध्याये आगच्छति क्षेत्रक्षेत्रज्ञ विभागयोगे, तद्वत् अत्र विक्षेपरहितम् इदं चैतन्यं, विक्षेपरहितम् इदं ब्रह्म, तत्र विक्षेपाः न सन्ति, आक्षेपाः न सन्ति, विक्षेपाः न सन्ति। एतैः सर्वैः मुक्तमिदं तत्त्वम्। एवं च स्वयं इदं चैतन्यं स्वयमिदं ब्रह्म असंस्पृष्टम् असंगरहितम् अर्थात् संगरहितम् असंगम्। अयम् एकः शब्दः महत्वपूर्णः वर्तते। नित्यमव्ययमुख सुखं निरञ्जनम्, तत्र एकः शब्दः अस्ति असंगम्। इदं चैतन्यम् असंगम्। यथा पुरुषोत्तम योगे उक्तं वर्तते भगवद्गीतायाम् असंगशस्त्रेण दृढेन छित्त्वा। तर्हि असंगशब्दस्य कः अर्थः भवति? सावधानेन श्रोतव्यम्। असंगशब्दस्य अर्थः भवति यस्मिन् मनुष्ये न स्थानस्य प्रभावः न वस्तुनः प्रभावः न व्यक्तेः प्रभावः, न स्थानस्य मोहः न वस्तुनः मोहः न व्यक्तेः मोहः। तादृशी अवस्था नाम असंगम्। तेन असंगेन, तेन असंगशस्त्रेण दृढेन चित्वा, यदा इदं शस्त्रम् अर्थात् असंगशस्त्रं दृढं भवति तदानीं मायायाः यः वृक्षः अस्ति तस्य छेदः भवति। निर्माणमोहा जितसंगदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्ति मूढा पदमव्ययं तत्। तस्मिन् समये ते अमूढाः महानुभावाः तत्पदं गच्छन्ति यद्गत्वा न निवर्तन्ते। परमात्मा कथयति तदेव मम धाम यत्र एकवारं जीवः कश्चित् आगच्छति, उत्तमः जीवः आगच्छति, मम अंशः आगच्छति, पश्चात् पुनः न गच्छति, अत्रैव तिष्ठति, किन्तु असंगशस्त्रेण दृढेन चित्वा, तदुक्तम्। तर्हि अत्र भगवत्पादाः पुनः कथयन्ति, किं कथयन्ति? तर्हि एवं प्रकारेण इदम् असंस्पृष्टं तत्त्वं चैतन्यं ब्रह्मतत्त्वम् अनल्पम् अर्थात् अनन्तम्, अनन्तं स्वल्पं नास्ति, अनल्पमस्ति, अनन्तमस्ति। एतस्य चैतन्यस्य काचित् मर्यादा नास्ति। यदि स्थूलरूपेण जगति अवलोकनं क्रियते चेत् एकः समुद्रः अस्ति, सः विशालः अस्ति, तथापि तस्य एका मर्यादा अस्ति, एका सीमा अस्ति, एकः तटः अस्ति। समुद्रात् अपि विस्तृतं यदि किमपि अस्ति चेत् एकमेव तत्त्वमस्ति, तत्तत्त्वमस्ति आकाशतत्त्वम्। भूतले सर्वाधिकं विस्तृतं तत्त्वमस्ति यत् समुद्रस्य तत्स्वरूपं विस्तृतं वर्तते, किन्तु समुद्रात् अपि विस्तृतं तत्त्वं यदि किमपि अस्ति चेत् आकाशतत्त्वम् इति कृत्वा कदाचित् कदाचित् शास्त्रेषु परमात्मनः स्वरूपविषये चर्चा भवति, उपमा देया भवति, तदानीम् आकाशतत्त्वस्य उपमा दीयते। व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति
मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। भगवत्पादानामेव इदं वचनं वर्तते, किन्तु तत्र किम् उक्तं? व्योमवद्व्याप्त। तर्हि इदं चैतन्यं व्योमवद्व्याप्तम् अस्ति, आकाशतत्त्ववत् विस्तृतं वर्तते, खमाकाशम्। तर्हि आकाशस्य उपमा कुत्रचित् दीयते, किन्तु तद् आकाशमपि तेनैव सृष्टं वर्तते, तस्य चैतन्यस्य नियन्त्रणे अस्ति आकाशतत्त्वं, किन्तु सर्वाधिकं विस्तृतमस्ति इति कृत्वा तस्य उपमा तत्र प्रदत्ता वर्तते। किन्तु तया उपमया चैतन्यतत्त्वं सीमितं न भवति, तथापि असीमितं वर्तते, विस्तृतं वर्तते। एतादृशस्य ब्रह्मतत्त्वस्य अत्र चर्चा कृता वर्तते। तर्हि क्षराक्षरयोः इदानीं निर्णयः क्रियते। तर्हि क्षरः अर्थात् यस्य व्ययः भवति, व्ययात् अपि इदं चैतन्यं भिन्नं वर्तते। प्रतिदिनम् अस्माकं शरीरस्य व्ययः भवति, भवतु केनापि पदार्थेन सह अस्माकं घर्षणं नास्ति, किन्तु तथापि प्रतिदिनम् इदं शरीरं क्षीणं भवति। कोऽपि पदार्थः कदा क्षीणः भवति? यदा तस्य घर्षणं भवति। तर्हि मानवदेहस्य तु घर्षणं न भवति। तर्हि स्थूललोचनाभ्याम् इदं ज्ञातुं न शक्यते, सूक्ष्मविचारेण इदं ज्ञातुं शक्यते यत् रात्रिन्दिवम् इदं शरीरं घर्षितं भवति। दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः। अत्र भगवत्पादैः पुनः उक्तं वर्तते यत् सूर्यः आगच्छति, दिवसः भवति, पुनः दिवसरूपेण एतस्य शरीरस्य दिवसेन सह तस्य घर्षणं भवति। यदा रात्रि आगच्छति, वयं सुप्ताः भवामः, तस्मिन् समयेपि एतस्य शरीरस्य घर्षणं भवति। एवं प्रकारेण इदं शरीरं क्षीणं भवति। तर्हि क्षीणं भवति नाम किं? तर्हि नष्टं भवति। शीर्यते इति शरीरं, शरीरस्य या व्युत्पत्तिः प्रदत्ता वर्तते, तेनाधारेण इदं वक्तुं शक्यते। तर्हि व्ययः भवति, क्षरः। एवं च परिवर्तनशीलं जगत्, अपरिवर्तनशीलं चैतन्यं। जगत् प्रतिक्षणं परिवर्तनशीलं वर्तते। क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः। तर्हि एवं प्रकारेण क्षीणं भवति, जगत् क्षीणं भवति, जगदीशः क्षीणः न भवति। कारणं तस्य सत्ता तु सर्वकालेषु सर्वयुगेषु वर्तते। अहमेवासमेवाग्रे नान्यद्यत् सदसत्परं पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। तत्र ईश्वरस्य ब्रह्मणः स्वरूपं दर्शितं प्रथमे श्लोके, द्वितीये श्लोके मायायाः स्वरूपं प्रदत्तं, तृतीये श्लोके जगतः पञ्चमहाभूतानां स्वरूपं दर्शितम्। एवं च चतुर्थे श्लोके उक्तं, जीवात्मने उक्तं यद् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। तर्हि यत् स्यात्, अत्र यत् नाम ब्रह्म, यत् नाम चैतन्यं, स्यात् नाम भवति भविष्यति च। कदा कुत्र? तर्हि सर्वत्र भविष्यति, सर्वदा भविष्यति, अर्थात् सर्वेषु देशेषु सर्वेषु कालेषु एतस्य ब्रह्मणः एव सत्ता भविष्यति, एतस्यैव ब्रह्मणः सत्ता वर्तते, एतस्यैव ब्रह्मणः अस्तित्वमस्ति सर्वत्र। तद्वत् अक्षर, अक्षरशब्दस्य अर्थः भवति परिवर्तनरहितः ईश्वरः, परिवर्तनरहितः। ईश्वरे परिवर्तनं नास्ति, सदा सर्वदा तस्य समानमेव अस्तित्वं वर्तते। चैतन्यस्य, ब्रह्मणः, ईश्वरस्य, भगवतः, परमात्मनः, विभोः स्वरूपं समानमेव वर्तते, सर्वासु अवस्थासु समानमेव। यथा उदेति सविता रक्त, रक्त एवास्तमेति च, सम्पत्तौ च विपत्तौ च महताम् एकरूपता। तर्हि तत्र एकरूपता भवति, समानशीलता भवति इति अत्र प्रोक्तं। तर्हि एवं प्रकारेण मायायाः सन्दर्भे अत्र भगवत्पादाः कथयन्ति यत् क्षराक्षराभ्यां विलक्षणमिदं चैतन्यं। कारणम् अस्माभिः अनुभूयते यत्
परिवर्तनशीलं वर्तते, किन्तु जगत् परिवर्तनशीलम् अस्ति, जगदीशः परिवर्तनशीलः नास्ति। अतः कुत्र परिवर्तनम् आगच्छति, कुत्र परिवर्तनं नागच्छति, एतद् विचारयति या सा प्रज्ञा, या सा बुद्धि, या सा विवेकबुद्धिः। कुत्र परिवर्तनम् आगच्छति, कुत्र परिवर्तनं नागच्छति इत्यस्य विचारः नाम विवेकपूर्णा बुद्धिः। एवं च चैतन्यतत्त्वेन एव इदं सर्वं प्रकाशितम् अस्ति। रात्रौ अन्धकारस्यापि एकं तेजः भवति, यथा दिवसे एकं तेजः भवति तद्वद् रात्रौ अपि एकं तेजः भवति। तत्तेजः अपि परमात्मनः वर्तते, तत्तेजः अपि ब्रह्मणः वर्तते, तत्तेजः अपि चैतन्यस्य वर्तते। एतादृशः विचारः कर्तव्यः। घनान्धकारः अस्ति तर्हि घनान्धकार इत्यत्र यत् घनत्वमस्ति तदपि चैतन्यं वर्तते। कीदृशी सृष्टिः तेन रचिता वर्तते, विचारः करणीयः भवति। अस्तु, एवं प्रकारेण इयं यात्रा चलति। ब्रह्मतत्त्वमसि भावयात्मनि इत्यस्यैव वाक्यस्य पुनः पुनः स्मरणं कृत्वा स्मारं अत्रैव इदं व्याख्यानं भगवच्चरणयोः समर्प्य द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयादधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ